नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। केरळराज्ये तृश्शूर् मण्डले भारतराष्ट्रस्य प्रथमपरिकल्पितायाः तृश्शूर् ज़ूओलॉजिकल् केन्द्रः इति मृगशालायाः शनिवासरे आरम्भः उद्घाटनं कृतः अस्ति। प्रकृत्या समं सञ्चरितुं वन्यजन्तूनां विशेषतां सम्यक् विज्ञातुम् एव च विनोदकेन्द्रं सज्जं भवति। शनिवासरे प्रभाते 8 होरासमये वन्यविभागमन्त्री ए.के. शशीन्द्रन् महोदयः, राजस्वमन्त्री के. राजन् प्रभृतयः प्रथमसन्दर्शकाः अभवन्। विनोदकेन्द्रस्य प्रवर्तनसमयः प्रभाते 9 होरासमयादारभ्य सायंकाले 5 होरासमयं यावत् भविष्यति। सोमवारे विनोदकेन्द्रस्य प्रवर्तनं नास्ति। पौराणां कृते प्रवेशनकरः 100 रूप्यकाणि, 5 वयसः प्रभृति द्वादश वयपर्यन्तं 30 रूप्यकाणि, वरिष्ठानां कृते 50 रूप्यकाणि, भिन्नशेषिजनेषु निःशुल्करूपेण च प्रवेशनं लभ्येत। किण्डर्गार्टन्, LKG, UKG छात्रेभ्यः प्रवेशनं च निःशुल्कं भविष्यति। द्विचक्रवाहनानां 25, ओटोरिक्षा यानानां 30, कार् जीप् वाहनानां 100, मिनी बस् यानानां 75+100, बस् यानानां 50+300 रूप्यकाणि च यानस्थानकररूपेण दातव्यानि। केरळराज्ये कोट्टयं मण्डले मन्नं पद्मनाभमहोदयस्य समाधौ पुष्पार्चनां कर्तुकामस्य उपराष्ट्रपतेः श्री CP राधाकृष्णन् महोदयस्य अनुमतिं विरुद्ध्य NSS नेतृत्वेन कृतनिर्णये विशदांशाः बहिः आगच्छन्ति स्म। अतीतसोमवारे चङ्गनाश्शेरी SB कलाशालायां शताब्दिदिनसमारोहे एव उपराष्ट्रपतिः आगच्छति स्म। उपराष्ट्रपतिना यथाकालं पुष्पार्चनासमयः न निगदितः। सुप्रधानव्यक्तेः सुरक्षाविषये करणीयं सुरक्षामानदण्डपालनम्। एतदर्थं मन्नं समाधिमण्डपस्थलं सुसज्जं च न अस्तीति कारणादेव अनुमतिनिषेधः अजायत इति NSS नेतृत्वसङ्घः न्यवेदयत्। धन्यवादः।